अथ श्री दकारादि दत्तात्रेय सहस्रनाम स्तोत्रम्। अथ ध्यानम्। यावद्वैतभ्रमस्तावन्न शान्तिर्न परं सुखम् अतस्तदर्थं वक्ष्येदः सर्वात्मत्वावबोधकम्। अथ श्री दकारादि श्री दत्त सहस्रनाम स्तोत्रम्। ओम दत्तात्रेयो दयापूर्णो दत्तो दत्तकधर्मकृत् दत्ताभयो दत्तधैर्यो दत्तारामोदरार्दनः। दवो दवघ्नो दकदो दकपो दकदाधिपः दकवासी दकधरो दकशायी दकप्रियः। दत्तात्मा दत्तसर्वस्वो दत्तभद्रो दयाघनः दर्पको दर्पकरुचिर्दर्पकातिशयाकृतिः। दर्पकी दर्पककलाभिज्ञो दर्पकपूजितः दर्पको नो दर्पकोक्षवेग हृद्दर्पकार्दनः। दर्पकाक्षीड् दर्पकाक्षी पूजितो दर्पकाधिभूः दर्पको परमो दर्पमाली दर्पकदर्पकः। दर्पः दर्पदो दर्पत्यागी दर्पातिगोदमी दर्भभृग्दर्भकृद्दर्भे दर्भस्थो दर्भपीठगः। दनुप्रियो दनुस्तुत्यो दनुजात्मजमोहहृत् दनुजघ्नो दनुजजिद्दनुजश्रीविभञ्जनः। दमो दमीड् दमकरो दमिबन्द्यो दमिप्रियः दमादियोगविद्दम्यो दम्यलीलो दमात्मकः। दमार्थी दमसम्पन्नलभ्यो दमनपूजितः दमदो दमसम्भाव्यो दममूलो दमीष्टदः। दमितो दमिताक्षश्च दमितेन्द्रियवल्लभः दमूना दमुनाभश्च दमदेवो दमालयः। दयाकरो दयामूलो दयावश्यो दयाव्रतः दयावान् दयनीयेशो दयितो दयितप्रियः। दयनीयानसूया भूर्दयनीयात्रिनन्दनः दयनीयप्रियकरो दयात्मा च दयानिधिः। दयार्द्रो दयिताश्वत्थो दयाश्लिष्टो दयाघनः दयाविष्यो दयाभीष्टो दयाप्तो दयनीयदृक्। दयावृतो दयापूर्णो दयायुक्तान्तरस्थितः दयालुर्दयनीयेक्षो दयासिन्धुर्दयोदयः। दरद्रावितवातश्च दरद्रावितभास्करः दरद्रावितवह्निश्च दरद्रावितवासवः। दरद्रावितमृत्युश्च दरद्रावितचन्द्रमाः दरद्रावितभूतौघो
दरद्रावितदैवतः दरास्त्रधिग्दरदरो दराक्षो दरहेतुकः दरदूरो दरातीतो दरमूलो दरप्रियः दरवाद्यो दरदवो दरधृग्दरवल्लभः दक्षिणावर्तदरपो दरोदश्नानतत्परः दरप्रियो दस्रवन्द्यो दश्रेष्ठो दस्रदैवतः दरकण्ठो दराभश्च दरहन्ता दरानुगः दररावद्रावितारिर्दररावार्दितासुरः दररावमहामन्त्रो दरारार्पितभीर्दरीट् दरधृग्दरबासी च दरशायी दरासनः दरकृद्दरहिच्चापि दरगर्भो दरातिगः दरिद्रपो दरिद्री च दरिद्रजनशेवधिः दरीचरो दरीसंस्थो दरीक्रीडो दरीप्रियः दरीलभ्यो दरीदेवो दरीकेतनहृत्स्थितिः दरार्तिहृद्दलनकृद्दलप्रीतिर्दलोदरः दलार्दनस्यनुग्राही दलादन सुपूजितः दलादगीतमहिमा दलादलहरी प्रियः दलाशनो दलचतुष्टयचक्रगतो दली द्विस्त्रशरपद्मगतिबिद्दशाश्राब्जबिभेदकः द्विषड्दलाब्जभेत्ता च द्व्यष्टाश्राब्जबिभेदकः द्विदलस्थो दशशतपत्रपद्मगतिप्रदः द्व्यक्षरावृत्तिकृद्व्यक्षो दशास्य वरदर्पः दवप्रियो दवचरो दवशायी दवालयः दवीयान्दववक्त्रश्च दविष्ठायनपारकृत् दवमाली दवदवो दवदोष निशातनः दवसाक्षी दवत्राणो दवारामो दवस्थगः दशहेतुर्दशातीतो दशाधारो दशाकृतिः दशषड्बन्धसंविद्धो दशषड्बन्धभेदनः दशाप्रदो दशाभिज्ञो दशासाक्षी दशाहरः दशायुधो दशमहाविद्यार्च्यो दशपञ्चदृक् दशलक्षणलक्ष्यात्मा दशषड्वाक्यलक्षितः दर्दुरभ्रातविहितध्वनि ज्ञापितवृष्टिकः दशपालो दशबलो दशेन्द्रियविहारकृत् दशेन्द्रियगणाध्यक्षो दशेन्द्रियदृगूर्ध्वजः दशैकगुणगम्यश्च दशेन्द्रियमलापः दशेन्द्रियप्रेरकश्च दशेन्द्रियनिबोधनः दशैकमानमेयश्च दशैकगुणचालकः दशभूर्दर्शनाभिज्ञो दर्शनादर्शितात्मकः
दशाश्वमेधतीर्थेष्टो दशास्य रथचालकः दशास्य गर्भहर्ता च दशास्य पुरभञ्जनः दशास्य कुलविध्वंसी दशास्यानुजपूजितः दर्शनप्रीतिदो दर्शयजनो दर्शनादुरः दर्शनीयो दशबलपक्षभिच्च दशार्तिः दशार्तिगो दशाशापो दशग्रन्थविशारदः दशप्राणबिहारी च दशप्राणगतिर्दृशिः दशाङ्गुलाधिकात्मा च दाशार्हो दश षट्सुभुक् दशप्रागाद्यङ्गुलीक करनम्रद्विडन्तकः दशब्राह्मणभेदज्ञो दशब्राह्मणभेदकृत् दशब्राह्मणसम्पूज्यो दशनार्तिनिवारणः दोषज्ञो दोषदो दोषाधिपबन्धुर्द्विषद्धरः दोषैकदृक्पक्षपाती दष्टसर्पार्तिशामकः दधिक्राश्च दधिक्रावगामी दध्यङ्मुनीष्टदः दधिप्रियो दधिष्णातो दधिपो दधिसिन्धुगः दधिभो दधिलिप्ताङ्गो दध्यक्षतविभूषणः दधिद्रप्सप्रियो दभ्रवेद्यविज्ञातविग्रहः दहनो दहनाधारो दहरो दहरालयः दर्हदृग्दहराकाशो दहराच्छादनान्तकः दग्धभ्रमो दग्धकामो दग्धार्तिर्दग्धमत्सरः दग्धभेदो दग्धमदो दग्धाधिर्दग्धवासनः दग्धारिष्टो दग्धकष्टो दग्धार्तिर्दग्धदुष्क्रियः दग्धासुरपुरो दग्धभुवनो दग्धसत्क्रियः दक्षो दक्षाध्वरध्वंसी दक्षपो दक्षपूजितः दाक्षिणात्यार्चितपदो दाक्षिणात्य सुभावगः दक्षिणाशो दक्षिणेशो दक्षिणासादिताध्वरः दक्षिणार्पितसल्लोको दक्षबामादिवर्जितः दक्षिणोत्तरमार्गज्ञो दक्षिण्यो दक्षिणार्हकः द्रुमाश्रयो द्रुमावासो द्रुमशायी द्रुमप्रियः द्रुमजन्मप्रदो द्रुस्थो द्रुरूपभवशातनः द्रुमत्वगम्बरो द्रोणो द्रोणीस्थो द्रोणपूजितः द्रुघणी द्रुद्यणास्त्रश्च द्रुशिष्यो द्रुमधर्मधृक् द्रविणार्थो द्रविणदो द्रावणो द्राविडप्रियः द्रावितप्रणताघो द्राक्फलो द्राक्केन्द्रमार्गवित् द्राघीय आयुर्दधानो द्राघीयान्द्राक्प्रसादकृत्
द्रुततोषो द्रुतगतिव्यतीतो द्रुतभोजनः द्रुफलाशी द्रुदलभुक् दृशद्वत्याप्लवादरः द्रुपदेड्यो द्रुतमतिर्द्रुतीकरणकोविदः द्रुतप्रमोदो द्रुतिधृग् द्रुतिक्रीडाभिचक्षणः दृढो दृढाकृतिर्दार्ढ्यो दृढसत्त्वो दृढव्रतः दृढच्युतो दृढबलो दृढार्थासक्तिवारणः दृढधीर्दृढभक्तिदृग् दृढभक्तिवरप्रदः दृढदृग् दृढभक्तिज्ञो दृढभक्तो दृढाश्रयः दृढदण्डो दृढयमो दृढप्रदो दृढाङ्गकृत् दृढकायो दृढध्यानो दृढाभ्यासो दृढासनः दृग्दो दृग्दोषहरणो दृष्टिद्वन्द्वविराजितः दृक्पूर्वो दृङ्मनोतीतो दृक्पूतगमनो दृगीट् दृगिष्टो दृष्ट्यभिशमो दृष्टिहेतुर्दृशत्तनुः दृग्लभ्यो दृक्त्रययुतो दृग्बाहुल्यविराजितः द्युपतिर्द्युपदृग्द्युस्थो द्युमणिर्द्युप्रवर्तकः द्युदेहो द्युगमो द्युस्थो द्युभूर्द्युलयो द्युमान् द्युनिङ्गति द्युतिद्यूनस्थानदोषहरो द्युभुक् द्यूतकृद्यूतहृद्यूतदोषहृद्यूतदूरगः दृप्तो दृप्तार्दनो द्योस्थो द्योपालो द्योनिवासकृत् द्रावितारिर्द्राविताल्पमृत्युर्द्रावितकैतवः द्यावा भूमि सन्धिदर्शी द्यावा भूमिधरो द्युदृक् द्योतकृत् द्योतहृद्योति द्योताक्षो द्योतदीपनः द्योतमूलो द्योतितात्मा द्योतो द्यौर्द्योतिताखिलः द्वयवादिमतद्वेषी द्वयवादिमतान्तकः द्वयवादिजयी दीक्षा द्वयवादि निवृन्तनः द्व्यष्टवर्षवयाद्व्यष्टनृपवन्द्यो द्विषट्क्रियः द्विषत्कलानिधिर्द्वीपि चर्मधृग् द्व्यष्टजातिकृत् द्व्यष्टोपचारदयितो द्व्यष्ट्यस्वरतनुर्द्विभित् द्व्यक्षराख्यो द्व्यष्टकोटिस्वजपीष्टार्थपूरकः द्विपाद्व्यात्मा द्विगुर्द्विषो द्व्यतीतो द्विप्रकाशकः द्वैतीभूतात्मको द्वैतीभूतचिद्वैधशामकः द्विसप्तभुवनाधारो द्विसप्तभुवनेश्वरः द्विसप्तभुवनान्तस्थो द्विसप्तभुवनात्मकः
द्विसप्तलोककर्ता द्विसप्तलोकाधिपो द्विषः द्विसप्तविद्याभिज्ञो द्विसप्तविद्याप्रकाशकः द्विसप्तविद्याविभवो द्विसप्तेन्द्रपदप्रदः द्विसप्तमनुमान्यश्च द्विसप्तमनुपूजितः द्विसप्तमनुदेवो द्विसप्तमन्वन्तरार्थिकृत् द्विचत्वारिंशदुद्धर्ता द्विचत्वारिकलास्तुतः द्विस्तनी गोरसास्पृग्द्विहायनी पालको द्विभुक् द्विसृष्टिर्द्विविधो द्विड्यो द्विपथो द्विजधर्मकृत् द्विजो द्विजातिमान्यश्च द्विजदेवो द्विजातिकृत् द्विजप्रेष्ठो द्विजश्रेष्ठो द्विजराजसुभूषणः द्विजराजाग्रजो द्विड्वीड् द्विजानन सुभोजनः द्विजास्यो द्विजभक्तो द्विजातिभृद् द्विजसत्कृतः द्विविधो द्व्यावृतिर्द्वन्द्ववारणो द्विमुखादनः द्विजपालो द्विजगुरुर्द्विजराजासनो द्विपात् द्विजिह्वसूत्रो द्विजिह्वफणच्छत्रो द्विजिह्वभृत् द्वादशात्मा द्वापरदृग् द्वादशादित्यरूपकः द्वादशीशो द्वादशारचक्रदृग् द्वादशाक्षरः द्वादशीपारणो द्वादश्चर्यो द्वादशषड्बलः द्वासप्ततिसहस्राङ्गनाडीगति विचक्षणः द्वन्द्वदो द्वन्द्वदो द्वन्द्वबीभत्सो द्वन्द्वतापनः द्वन्द्वार्तिहृत् द्वन्द्वसहो द्वया द्वन्द्वातिगो द्विगः द्वारदो द्वारविद्वास्थो द्वारधृग् द्वारिकाप्रियः द्वारकृद्वारगो द्वारनिर्गमक्रममुक्तिदः द्वारभृद्वारनवको गतिसंस्कृतिदर्शकः द्वैमातुरो द्वैतहीनो द्वैतारण्यविनोदनः द्वैतास्पृग्द्वैतगो द्वैताद्वैतमार्गविशारदः दाता दातृप्रियो दावो दारुणो दारदाशनः दानदो दारुवसतिर्दास्यज्ञो दाससेवितः दानप्रियो दानतोषो दानज्ञो दानविग्रहः दास्यप्रियो दासपालो दास्यदो दासतोषणः दावोष्णहृद्दान्तसेव्यो दान्तज्ञो दान्तवल्लभः दातदोषो दातकेशो दावचारी च दावपः दायगृद्दायभुग्दारस्वीकारविधिदर्शकः दारमान्यो दारहीनो
दारमेधि सुपूजितः दानवान् दानवारातिर्दानवाभिजनान्तकः दामोदरो दामकरो दारस्नेहात्तचेतनः दर्वीलेपो दारमोहो दारिका कौतुकान्वितः दारिकादोद्धारकश्च दातदारुकसारथिः दाहकृद्दाहशान्तिज्ञो दाक्षायण्यधिदैवतः द्राम्बीजो द्राम्मनुर्दान्तशान्तो परतवीक्षितः दिव्यकृद् द्रव्यविद्दिव्यो दिविस्पृक् दिविजार्थदः दिक्पो दिक्पतिपो दिग्विद्दिगन्तरलुठद्यशः दिग्दर्शनकरो दिष्टो दिष्टात्मा दिष्टभावनः दृष्टो दृष्टान्तदो दृष्टातिगो दृष्टान्तवर्जितः दिष्टं दिष्टपरिच्छेदहीनो दिष्टनियामकः दिष्टास्पृष्टगतिर्दिष्टेड् दिष्टकृद्दिष्टचालकः दिष्टदाता दिष्टहन्ता दुर्दिष्टफलशामकः दिष्टव्याप्तजगद्दिष्टसंशको दिष्टयत्नवान् दितिप्रियो दितिस्तुत्यो दितिपूज्यो दितिष्टदः दितिपाखण्डदावो दिग्दिनचर्यापरायणः दिगम्बरो दिव्यकान्तिर्दिव्यगन्धोऽपि दिव्यभुक् दिव्यभावो दीदिविकृद्दोषहृद्दीप्तलोचनः दीर्घजीवी दीर्घदृष्टिर्दीर्घाङ्गो दीर्घबाहुकः दीर्घश्रवा दीर्घगतिर्दीर्घवक्षाश्च दीर्घपात् दीनसेव्यो दीनबन्धुर्दीनपो दीपितान्तरः दीनोद्धर्ता दीप्तकान्तिर्दीप्रक्षुरसमायनः दीप्यन् दीक्षितसम्पूज्यो दीक्षादो दीक्षितोत्तमः दीक्षणीयेष्टिकृद्दीक्षा दीक्षाद्वय विचक्षणः दीक्षाशी दीक्षितान्नाशी दीक्षाकृद्दीक्षितादरः दीक्षितार्थ्यो दीक्षिताशो दीक्षिताभीष्टपूरकः दीक्षापटुर्दीक्षितात्मा दीद्यद्दीक्षितगर्भहृत् दुष्कर्मः दुष्कृतज्ञो दुष्कृतिपावनः दुष्कृत्साक्षी दुष्कृतहृत् दुष्कृदः दुष्कृदार्तिदः दुष्क्रियान्तो दुष्करकृद् दुष्क्रियाघनिवारकः दुष्कुलत्याजको दुष्कृत्पावनो दुष्कुलान्तकः दुष्कुलाघहरो दुष्कृद्गतिदो दुष्करक्रियः दुष्कलङ्कविनाशी दुष्कोपो
दुष्कंटकार्दनः दुष्कारी दुष्करतपा दुःखदो दुःखहेतुकः दुःखत्रयहरो दुःखत्रयदो दुःखदुःखदः दुःखत्रयार्तिविद् दुःखिपूजितो दुःखशामकः दुःखहीनो दुःखहीनभक्तो दुःखविशोधनः दुःखकृद्दुःखदमनो दुःखितारिश्च दुःखनुत् दुःखातिगो दुःखलहा दुःखेटार्ति निवारणः दुःखेट दृष्टिदोषघ्नो दुःखगारिष्टनाशकः दुःखेचरदशार्तिघ्नो दुष्टखेटानुकूल्यकृत् दुःखोदर्काच्छादको दुःखोदर्कगतिसूचकः दुःखोदर्कार्थसन्त्यागी दुःखोदर्कार्थदोषदृक् दुर्गा दुर्गार्तिहृद् दुर्गे दुर्गेशो दुर्गसंस्थितः दुर्गमो दुर्गमगतिर्दुर्गारामश्च दुर्गभूः दुर्गानवकसम्पूज्यो दुर्गानवकसंस्तुतः दुर्गभिद् दुर्गतिर्दुर्गमार्गगो दुर्गमार्थदः दुर्गतिघ्नो दुर्गतिदो दुर्ग्रहो दुर्गहार्तिहृत् दुर्ग्रहावेशहृत् दुष्टग्रहनिग्रहकारकः दुर्ग्रहोच्चाटको दुष्टग्रहजिद् दुर्गमादरः दुर्दृष्टिबाधाशमनो दुर्दृष्टिभयहापकः दुर्गुणो दुर्गुणातीतो दुर्गुणातीतबल्लभः दुर्गन्धनाशो दुर्घातो दुर्घटो दुर्घटक्रियः दुश्चर्यो दुश्चरित्रारिर्दुश्चिकित्स्यगदान्तकः दुश्चित्ताह्लादको दुश्चिच्छास्ता दुश्चेष्टशिक्षकः दुश्चिन्ताशमनो दुश्चिद्दुश्छन्दविनिवर्तकः दुर्जयो दुर्जरो दुर्जिज्जयी दुर्जेयचित्तजित् दुर्जाप्यहर्ता दुर्वार्ता शान्तिर्दुर्जातिदोषहृत् दुर्जनारिर्दुश्चवनो दुर्जनप्रान्तहापकः दुर्जनार्तो दुर्जनार्तिहरो दुर्जलदोषहृत् दुर्जीवः दुष्टहन्ता दुष्टार्तपरिपालकः दुष्टविद्रावणो दुष्टमार्गभिद् दुष्टसङ्गहृत् दुर्जीवहत्या सन्तोषो दुर्जनाननकीलनः दुर्जीववैरहृद्दुष्टोच्चाटको दुस्तरोद्धरः दुष्टदण्डो दुष्टखण्डो दुष्टधृग् दुष्टमुण्डनः दुष्टभावोपशमनो दुष्टविद्दुष्टशोधनः
दुस्तर्कहृद्दुस्तर्कारिर्दुस्तापपरिशान्तिकृत् दुर्दैवहृद् दुन्दुभिघ्नो दुन्दुभ्याघातहर्षकृत् दुर्धीहरो दुर्नयहृद्दुःपक्षिध्वनिदोषहृत् दुष्प्रयोगोपशमनो दुष्प्रतिग्रहदोषहृत् दुर्बलाप्तो दुर्बोधात्मा दुर्बन्धश्चिद्दुरत्ययः दुर्बाधाहृद् दुर्भयहृद् दुर्भ्रमोपशमात्मकः दुर्भिक्षहृत् दुर्यशोहृत् दुरुत्पातोपशामकः दुर्मन्त्रयन्त्रतन्त्रच्छिद् दुर्मित्रपरितापनः दुर्योगहृत् दुराधर्षो दुराराध्यो दुरासदः दुरत्ययस्वमायाब्धि तारको दुरवग्रहः दुर्लभो दुर्लभतमो दुरालापाघशामकः दुर्नामहृत् दुराचारपावनो दुरपोहनः दुराश्रमागहृद्दुर्ग पथलभ्यचिदात्मकः दुरध्वपारदो दुर्भुक्पावनो दुरितार्तिहा दुराश्लेषाघहर्ता दुर्मैथुनैनो निवर्हणः दुरामयान्तो दुर्वैरहर्ता दुर्व्यसनान्तकृत् दुस्सहो दुःशकुनहृत् दुःशील परिवर्तनः दुःशोकहृद्दुःशङ्काहृत् दुस्सङ्गभयवारणः दुस्सहाभो दुस्सहदृग् दुःस्वप्नभयनाशनः दुस्सङ्गदोष सञ्जात दुर्मनीषाभिशोधनः दुस्सङ्गिपापदहनो दुःक्षणाघ निवर्तनः दुःक्षेत्रपावनो दुःक्षुद् भयहृत् दुःक्षयार्तिहृत् दुःक्षत्रहृच्च दुर्ज्ञेयो दुर्ज्ञानपरिशोधनः दूतो दूतेरको दूतप्रियो दूरश्च दूरदृक् दूनचित्ताह्लादकश्च दूर्वाभो दूष्यपावनः देदीप्यमाननयनो देवो देदीप्यमानभः देदीप्यमानरदनो देश्यो देदीप्यमानधीः देवेष्टो देवगो देवी देवता देवतार्चितः देवमातृप्रियो देवपालको देववर्धकः देवमान्यो देववन्द्यो देवलोकप्रियंवदः देवारिष्टहरो देवाभीष्टदो देवतात्मकः देवभक्तप्रियो देवहोता देवकुलाद्रितः देवतन्तुर्देवसम्पद्देवद्रोहि सुशिक्षकः देवात्मको देवमयो
देवपूर्वश्च देवभूः देवमार्गप्रदो देवशिक्षको देवगर्वहृत् देवमार्गान्तरायघ्नो देवयज्ञादिधर्मधृक् देवपक्षी देवसाक्षी देवदेवेश भास्करः देवारातिहरो देवदूतो दैवतदैवतः देवभीतिहरो देवगेयो देवहविर्भुजः देवश्राव्यो देवदृश्यो देवर्णी देवभोग्यभुक् देवीशो देव्यभीष्टार्थो देवीड्यो देव्यभीष्टकृत् देवी प्रियो देवकीजो देशिको देशिकार्चितः देशिकेड्यो देशिकात्मा देवमातृकदेशपः देहकृद्देहधृग्देही देहगो देहभावनः देहपो देहदो देहचतुष्टय विहारकृत् देहीति प्रार्थनीयश्च देहबीजनिकृन्तनः देवनास्पृग्देवनकृद्देहास्पृग् देहभावनः देवदत्तो देवदेवो देहातीतोऽपि देहभृत् देहदेवालयो देहासङ्गो देहरथेष्टगः देहधर्मा देहकर्मा देहसम्बन्धपालकः देयात्मा देयविद्वेषापरिच्छिन्नश्च देशकृत् देशपो देशवान् देशी देशज्ञो देशिकागमः देशभाषापरिज्ञानी देशभूर्देशपावनः देश्यपूज्यो देवकृतोपसर्गनिवर्तकः दिविषद्विहिता वर्षातिवृष्ट्यादीति शामकः दैवी गायत्रिका जापी दैवसम्पत्तिपालकः दैवी सम्पत्तिसम्पन्न मुक्तिकृद्दैवभावगः दैवसम्पत्त्यसम्पन्न छायास्पृग् दैत्यभावहृत् दैवदो दैवफलदो दैवादित्रिक्रियेश्वरः दैवानुमोदनो दैन्यहरो दैवज्ञ देवतः दैवज्ञो दैववित्पूज्यो दैविको दैन्यकारणः दैत्याञ्जनहृतस्तम्भो दोषत्रयशमप्रदः दोषहर्ता दैवभिषग् दोषदो दोर्द्वयान्वितः दोषज्ञो दोहदाशंसी दोग्धा दोष्यन्ति तोषितः दौरात्म्यदूरो दौरात्म्यहृद्दौरात्म्यार्तिशान्तिकृत् दौरात्म्यदोषसंहर्ता दौरात्म्यपरिशोधनः
दौर्मनस्य हरो दौत्यकृद्दौत्योपास्तशक्तिकः दौर्भाग्यदोऽपि दौर्भाग्यहृद्दौर्भाग्यार्तिशान्तिकृत् दौष्ट्यत्रो दौष्कुल्यदोषहृद्दौष्कुल्याधिशामकः दन्दशूकपरिष्कारो दन्दशूककृतायुधः दन्तिचर्मपरिधानो दन्तुरो दन्तुरारिहृत् दन्तुरघ्नो दण्डधारी दण्डनीतिप्रकाशकः दाम्पत्यार्थप्रदो दम्पत्यर्च्यो दम्पत्यभीष्टदः दम्पतिद्वेषशमनो दम्पतिप्रीतिवर्धनः दन्तोलूखलको दंष्ट्री दन्त्यास्यो दन्तिपूर्वगः दम्भोलिभृद्दम्भहर्ता दण्ड्यविद्दंशवारणः दन्द्रम्यमाणशरणो दन्त्यश्वरथपत्तिदः दन्द्रम्यमाणलोकार्तिकरो दण्डत्रयाश्रितः दण्डपाण्यर्चपद्दण्डि वासुदेवस्तुतोऽवतु। इति श्रीमद्दकारादि दत्तनामसहस्रकम् पठतां शृण्वतां वापि परानन्दपदप्रदम्। इति श्री परमपूज्य परमहंसपरिव्राजकाचार्य श्री श्री श्रीमद्वासुदेवानंद सरस्वती यतिवरेण्यविरचितं दकारादि दत्तसहस्रनामस्तोत्रं सम्पूर्णम्। श्री दत्तात्रेयार्पणमस्तु।